साकारं सच्चिदानंद धर्मरूपम अहं भजे। श्रीराम कर्णामृते द्वादशतमो श्लोकः। श्रीरामं सरसीरुहाक्षममलं दूर्वाङ्कुरस्यामलं विद्युत्कोटिनिभप्रभाम्बरधरं वीरासनाधिष्ठितं वामाङ्कोपरि संस्थितां जनकजामालिङ्ग्यतां बाहुना तत्त्वं चापर पाणिना मुनिगणानाज्ञापयन्तं भजे। श्रीरामं सरसीरुहाक्षममलं दूर्वाङ्कुरस्यामलं विद्युत्कोटिनिभप्रभाम्बरधरं वीरासनाधिष्ठितं वामाङ्कोपरि संस्थितां जनकजामालिङ्ग्यतां बाहुना तत्त्वं चापर पाणिना मुनिगणानाज्ञापयन्तं भजे। श्रीरामः सिंहासने कथम् आसीनः, कथं दया दृश्य, कथम् अस्माकं दर्शनं यच्छति इति अस्मिन् श्लोके भगवत्पादः विवरणं कृतवन्तः। श्रीरामस्वरूपं सिंहासनस्थं श्रीरामं सीतासमेतरामं सुगुणाभिरामं शुभकरं दिव्यमङ्गलप्रदं श्रीरामं सरसीरुहाक्षममलं। सरसीरुहाः पद्माणि, पङ्के जातानि पद्माणि, यथा तेषां दळे यथा भवन्ति यथा आकृतिना निर्मलत्वात् अतिविस्तृतया भवन्ति भवतः, तथा श्रीरामस्य नेत्रयुगलमपि पद्ममिव भासते, पद्मदळमिव भासते। सरसीरुहाक्षम् अमलम्, अमलं पवित्रं, पवित्रयुक्तत्वेन तस्य नेत्रयुगलं प्रतिभाति। दूर्वाङ्कुरस्यामलं, देहवर्णं, दूर्वाङ्कुराणि सज्जैव उद्भिज्यानि, दूर्वाङ्कुराणि किञ्चित् श्यामवर्णेन हरितवर्णमिश्रमेण कथं प्रतिभान्ति, कथं वर्णमिश्रमेण भवन्ति दूर्वाङ्कुराणि, तथा श्यामलवर्णयुक्तं देहं भवति श्रीरामस्य। विद्युत्कोटिनिभप्रभाम्बरधरम्, स श्रीरामः पीतवस्त्राम्बरधारी विष्णुः इति वयं शृणुमः। विद्युत्कोटिनिभाप्रभाम्बरधरं तथा कोटिविद्युत्प्रभा, कोटिसङ्ख्याकाः विद्युत्प्रभाः यथा प्रकाश्यन्ते तथा शोभायमानं प्रभायमानं अम्बरधरं वस्त्र
धारिणम्। विद्युत पीतवर्ण पीतवर्णेन प्रकाश्यते तथैव कोटि विद्युत कांति समप्रभायुक्तं वस्त्रं धृतवान् स रामः। वीरासनाधिष्ठितं सिंहासने वीरासनेन संस्थितः स रामः। वामांकोपरि संस्थितां जनकजाम् आलिंग्यतां बाहुना। रामस्य अंके वामांके जनकजा सीता संस्थिता भवति। तां प्रेमपूर्वकतया दक्षिण बाहुना वाम बाहुना किंचित् आलिंग्य स भगवान् स्थितः सिंहासने। दक्षिणकरेण मुनिगणानां प्रति तत्त्वं कथयन्तु, शास्त्रज्ञानं कथयन्तु इति दक्षिणकरेण सूचितवन्तं सूचयन्नस्ति रामः, आज्ञापयन्नस्ति रामः मुनिगणानां प्रति। धर्मशास्त्राणि ज्ञान चर्चा अथवा आत्मविचारण तत्पर विषयान् चर्चां कुर्वन्तु कथयन्तु इति अपरपाणिना दक्षिणपाणिना सः रामः निर्दिशति मुनिगणानां प्रति। तं सिंहासनस्थं वीरासनस्थं सीता समेत विराजमानं मुनिगणपरिवृतं रामं भजामि इति भगवत्पादः अस्मान् प्रति एवं प्रकारेण श्रीरामं दर्शयन्तु इति उपदिशन्ति। पुनः एकवारं श्रीरामं सरसीरुहाक्षममलं दूर्वाङ्कुरश्यामलं विद्युत्कोटिनिभप्रभाम्बरधरं वीरासनाधिष्ठितं वामांकोपरि संस्थितां जनकजामालिंग्यतां बाहुना। तत्त्वं चापरपाणिना मुनिगणानाज्ञापयन्तं भजे। स्वस्ति।